भक्तहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते रश्मिमन्दं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एव देवासुरगणान् लोकान् पादिकवस्तिभिः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते एष ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालो यमः सोमो ह्यपाम्पतिः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते यश्विनो मरुतो मनुः वायुर्वाग्नि प्रजा प्राण हृदुकर्ता प्रभाकरः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते आदित्य सविता सूर्य खगशोषा गभस्तिमान् सुवर्ण सखशो भानुर्हिरण्यरेता दिवाकर कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते हरिदर्श्व सहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मत्तन् शम्भुत्विष्ट मार्ताण्डांशुमान् कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते हिरण्यगर्भ शिशिरः स्तपनो भास्करो रविः अग्निगर्भो अदिते पुत्र शङ्कर शिशिरनाशनः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं
भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते व्योमनाथस्तमो भेति मृगयजुस्सामपारगः धनवृष्टिरपान् मित्रो विन्ध्यवीतिलपवङ्गम् कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते आतपी मण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्त सर्वभवोद्भवः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते नक्षत्रग्रहताराण अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्ते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते नमः पूर्वाय गिरये लक्ष्मीमायाद्रये नमः ज्योतिर्गणानां पतये दिनादिपतये नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते जयाय जयभद्र नित्यानन्देश्वर परमशिवसमारम्भाम् नित्यानन्देश्वरि पराशक्तिमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् I welcome you all with my love and respects. I welcome all the devotees, disciples, Samajis, Satsangis, Shrimahans, Mahans, Tanedar Kotari, visitors, viewers, Kayakalpa Yoga participants, Nityananda Hindu University students, Nityananda E-Gurukul students and everyone watching live on Nityananda TV, YouTube Live, Facebook Live, Enlighten app, Kailasa TV, Hinduism Now TV, Twitter and two-way video conferencing having Nayanadiksha. I welcome all of you with my love and respects. Paramashiva's direct message today for all of us, blessings on this auspicious Magara Shankaranti. It is time to allow the Jnana Surya, who is embodiment of ultimate, Paramburul, Parabrahma, Parandama, Paramashiva, Parashakti,
Let's connect with him. Allow the Surya Paramburul, to radiate through all of us, clean up the whole past and create new, fresh life energy in all of us. Blessings on this auspicious Makara Sankranti is the message. The Uttarayana is beginning. It's called Uttarayana Punyakala. This year, it has started few days earlier itself. Very rarely, once in few decades, the Uttarayana starts few days before the Makara Sankranti. The energy, just like a leap year, not once in 4 years, but once in maybe 10 year or 15 year, few days before itself, that Uttarayana energy starts, before Makara Sankranti itself. And I want to tell you, when Udupi Swamiji left the body, had Videha Mukti few days before, I was wondering, he's a great yogi. No doubt he's a great yogi. I was wondering why he did not wait for just few days, Makara Sankranti and Uttarayana Punyakala, why he left the body few days before. Then I realized that cosmically, the cosmic energy, already the Uttarayana Punyakala started this year, because usually that alignment, adjustment happens once in 12 years or maybe a decade. So this year, that due to that alignment, few days before itself the Uttarayana Punyakala started. Before the Makara Sankranti, the energy has started. That is why Udupi Swamiji left the body to reach Vaikunta, and all my gurus, understand? I can give you a long list. Almost all my gurus, my predecessors, my gurus and my predecessors left the body exactly on Uttarayanam. Let me start with Kuppammal. Kuppammal, 26th January 1995. Just waited for Uttarayanam. The moment Uttarayanam started, she left the body. Uttarayanam usually starts by 15th, and she left the body. Isakki Swamigal, that year also, Isakki Swamigal left the body in 1991. That year also, the Uttarayanam has started just few days before. He left the body on 9th January. Usually Uttarayanam starts on 15th January. That year also, it started just few days before, like this year. And exactly the moment Uttarayanam started, he left the body. I can give you the long list. Tiruchi Swamigal, he just waited for Uttarayanam. The day Uttarayanam started, he left the body. And Balagangadharanatha Mahaswamiji of Adichunchanagiri Mahasamsthana, just he waited. That year also, just 2-3 days before Uttarayanam started. The moment Uttarayanam started, he left the body. I can give you the long list of the great beings. Just waited for Uttarayanam. The moment Uttarayanam starts, they leave the body. The Uttarayanam is such an auspicious time. Actually, the Tiruvannamalai Brahmotsavam, if I have to tell you the truth as it is, when I read the old documents of Sthala Varalaru, Sthanigara Varalaru, and Maniyam, see, these are the handwritten documents maintained as Talapatra. Sri Talapatra means in palm leaves, sometimes the goat skin, and much later the bamboo
crush bamboo crushed and made as a rough paper. In those days, that old time, like a thick pad kind of a paper. These were the documents. If I see and refer those documents, many times I had the fortune of seeing those old documents through those days that Shivacharyas, even though I never had a copy. Now I am trying to request all of them, whoever has anything, please at least help us digitize and upload for the whole world to know our history. When I was referring some of the old Sthala Varalaru, Sthanigar Varalaru of Arunachaleshwara temple and Maniyam, those old documents in those days, I came to know the original Brahmotsavam of Arunachaleshwara temple is this Uttarayana Punyakala Brahmotsavam. This was the original Brahmotsavam. Kartika Deepam was Mahotsavam, like a one-day festival. It was not like a Brahmotsavam. Much later, when I say much later, in some 1,000 years before. It was only last 1,000 years that Kartika Deepam is celebrated as Brahmotsavam. Before 1,000 years, it was Uttarayana Punyakalam and Dakshinayana Punyakalam. In the month of Ani and in the month of Tai, these are the 2 months the main Brahmotsavams are happening. This is a very auspicious, most auspicious time of the year. Refresh ourselves. And today we have a great celebration worshipping Surya, the Paramborul, Surya Paramborul, for gracing all of us and blessing the whole humanity and whole universe with his auspicious presence. Today we have great worship, Pongal celebration in Adi Kailasa. In Adi Kailash, Pongal celebration, we have today we have a great Pongal celebration and we will be worshipping Surya Paramborul, and we will also be having the Pongal celebrations and worship of Surya. Let's first offer our devotion to Surya Paramborul and receive his grace by offering the Arati and devotion, then continue the satsang. ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते आदित्य सविता सूर्य खगशोषागवस्तिमान् सुवर्ण सखशोभानुर्हिरण्यरेता दिवाकर कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते हरिदश्व सहस्र ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यात् न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तम् अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति
ॐ श्री शिवसूर्याय नमो नमः सर्वदेवदेवी स्वरूपाय भगवते श्री नित्यानंद परमशिवाय नमः। मकर संक्रमण पुण्यकाले गुलान्नपाकार्थं कर्पूरनीराजनं सन्दर्शयामः। ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। ॐ श्रीर्वर्चस्यमायुष्यमारोग्यमाविधात् शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। शतमानं भवति शतायुः पुरुषः शतायुष्येवेन्द्रिये प्रतितिष्ठति। रोचनो रोचनः शोभनः शोभमानः कल्याणः। धवलाम्भोरुहारूढं दाडिमी कुसुमप्रभं स्फुरद्रक्तमहातेजो वृत्तमण्डलमध्यगम् अंसासक्तस्फुटश्वेतसणालाब्जकरद्वयम् एकास्यं चिन्तयेद्भानुं द्विनेत्रं रक्तवाससम्। ॐ खं खशोल्काय सूर्यमूर्तये नमः। ॐ भां भानुनेत्राभ्यां नमः। ॐ ह्रीं ह्रीं सः शिवसूर्याय नमो नमः। ॐ प्रातरग्निं प्रातरिन्द्रगं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगं हुवेम प्रातर्जितं भगमुग्रगं हुवेम वयं पुत्रमदितेर्यो विधर्ता आध्रश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमान् धियमुदवददन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रनृभिर्नृवन्तस्याम उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयं देवानागं सुमतौ स्याम भग एव भगवागम् अस्तु देवास्तेन वयं भगवन्तस्याम तन्त्वा भग सर्व इज्जो हवीमि स नो भग पुरयेता भवेह समध्वरायोषसो नमन्तदधिक्रावे वशुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वावाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु भाग्यदेवताभ्यो नमो नमः। परं भक्तहृदय निवासिनं नित्यानन्दं नमोस्तुते। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदय निवासिनं नित्यानन्दं नमोस्तुते। कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं
भक्तहृदय निवासिनं नित्यानन्दं नमोऽस्तुते Yes. Now listen. Paramashiva, the ultimate, manifests as strong force called Surya and blesses the whole universe. Today is the day we connect with Surya, offer our devotion, gratitude, receive his blessings, support, energy to have a new life externally and internally, both. So, extremely powerful. Listen, extremely powerful. Most strongest force we human beings experience is Surya's grace. Let's connect with Surya today, receive his grace and blessings, and awaken our Kundalini Shakti and experience enlightenment. Today we will be having multiple programs, like when the milk is overflowing, we will be offering worship to Surya. So we will wait exactly when that milk is overflowing. We will again go to Adi Kailash and offer worship to Sri Surya, Surya Paramburul. And then we have meditation process to connect with Surya today. We have multiple programs. I'll be here with you all. Stay tuned continuously for this auspicious Makara Sankranti celebration. Today, too many auspicious things. Sabarimala Ayyappa gives darshan as Jyoti Swarupi, and too many wonderful auspicious things happen. Arunachaleshwara himself comes and gives darshan to Surya. Today and tomorrow, there will be grand celebration in Arunachala called Tiruvudal Festival. And the house and the street in which I was born and brought up is named as Tiruvudal Street because of this celebration, this Brahmotsavam, which used to be the main Brahmotsavam. Now it is celebrated as Brahmotsavam as one more. Like Tiruvannamalai temple has so many Brahmotsavams. In that, this one is also became one more Brahmotsavam. But 1000 years before, this used to be the main Brahmotsavam. Now the main Brahmotsavam is Kartiki Deepam celebration, Kartiki Deepam Brahmotsavam, and this becomes one of the Brahmotsavams. And we have a lot of celebrations today and tomorrow. Stay tuned. After a break, we'll continue to have the further celebrations one by one.
शिवोऽहम् ॐ नित्यानन्द परम कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एव देवासुरगणान् लोकान् पादिकवस्थितिः कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते एष ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालो यमः सोमो ह्यपाम्पतिः कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते सवसाध्या ह्यश्विनो मरुतो मनुः वायुर्वाग्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते आदित्य सविता सूर्य खगशोषा गभस्तिमान् सुवर्ण सखशो भानुर्हिरण्यरेता दिवाकर कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते हरिदश्व सहस्रार्चि सप्त सप्तिर्मरीचिमान् तिमिरोन्मत्तन् शम्भुत्विष्ट मार्ताण्डांशुमान् कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते हिरण्यगर्भ शिशिरः स्तपनो भास्करो रविः अग्निगर्भो अदिदे पुत्र शङ्कः शिशिरनाशनः कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते व्योमनाथस्तमो भेति मृगयजुस्सामपारगः घनवृष्टिर्नपान् मित्रो विन्ध्यवीतिलपवङ्गम् कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम् नित्यानन्दं नमोस्तुते आतपी मण्डले मृत्यु पिङ्गल सर्वतापनः कविर्विश्वो महातेजा रक्त सर्वभवोद्भवः कोटि सूर्य स्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्त हृदय निवासिनम्
नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनम् नित्यानन्दं नमोऽस्तुते नक्षत्र ग्रहताराण अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनम् नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनम् नित्यानन्दं नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनादिपतये नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनम् नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनम् नित्यानन्दं नमोऽस्तुते भद्राय हर्यक्ष्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनम् नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनम् नित्यानन्दं नमोऽस्तुते नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः कोटिसूर्य Blessings, Makara Sankranti blessings to all of you. உலகம் முழுவதிலும் இருக்கும் அனைத்து தமிழ் மக்களுக்கும் இனிய பொங்கல் நல்வாழ்த்துக்கள். பொங்கல் பொங்கியது பரமசிவன் பேரருளால். நம் வாழ்விலெல்லாம் எல்லா நலன்களும் மங்களங்களும் எல்லா நன்மையும் பரம்பொருளின் பேரருளால் பொங்கி சூரியனின் நல்லாசியும் நல்சக்தியும் என்றும் நமக்கு வாழ்க்கையாயிருந்து வாழ வைக்கட்டும். பொங்கல் பொங்கியது, பொங்கலோ பொங்கல். எல்லோருக்கும் பொங்கல் நல்வாழ்த்துக்கள். Happy Makara Sankranti to everyone, and all over the world Hindus are celebrating this festival with various names like Makara Sankranti, Pongal, and so many other names. Blessings to everyone on this auspicious day in Adi Kailash courtyard and main temple, Nityanandeshwara Paramashiva temple. Everywhere the celebration is happening. In all the temples all over the world, the Pongal celebration is happening. In Trishulam, Sarvagnapeetam, everywhere it is happening. Wonderful blessings for everyone on this auspicious occasion of great Makara Sankranti celebration. So now, let's connect with Surya Paramburul, the ultimate, manifesting as Surya, blessing all of us with the life. Sit straight. With the grace of Paramashiva, Sri Surya, we will all be connected to Surya's blessings and energy and grace now. He will manifest all the blessings in our life. Sit meditating on Sri Surya, Surya Paramburul, Shiva Surya Paramburul, Paramashiva Surya Paramburul,
connecting with him, chanting the Mahavagya intensely. Now, with the grace of Paramashiva, we will all be connected to Shiva Surya. Kundalini Shakti, wake up in everyone. By the grace of Paramashiva, Shiva Surya, let him manifest through me, through this being, and bless all of us, grace all of us with the darshan blessings of Shiva Surya. नित्यानन्दं नमोस्तुते सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं कोटिसूर्यस्वरूपिणम् आनन्दगन्धर्वम् ॐ सौं शिवसूर्याय नमः. आनन्दगन्ध ईश्वरं भक्तहृदयनिवासेनं नित्यानन्दं नमोस्तुते रश्मिमन्तं ॐ सौं शिवसूर्याय नमः. जयस्व विभस्वन्तं भास्करं भुवनेश्वरं कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासेनं नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदय ॐ शिवसूर्याय नमः. रश्मिभावनः एव देवासुरगणान् लोकादिकपस्तिभिः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदय कुण्डलिनी, wake up. नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध Kundalini, wake up हृदयनिवासेनम् in everyone. आनन्दं नमोस्तुते एष ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालो नमः सोमो ह्यपाम्पतिः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते यश्विनो मरुतो मनुः वायुर्वाग्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते आदित्य सविता सूर्य खगशोषागभस्तिमान् सुवर्ण सखशोभानुर्हिरण्यरेता दिवाकर कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते हरिदश्व सहस्रार्चि सप्त सप्तिर्मरीचिमान् तिमिरोन्मत्तन् शम्भुत्विष्ट मार्ताण्डांशुमान् कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरं
भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते हिरण्यगर्भ शिशिरः स्तपनो भास्करो रविः अग्निगर्भो अतिदे पुत्र शङ्कः शिशिरनाशनः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते व्योमनाथस्तमो भेति मृगयजुस्सामपारगः घनवृष्टिर्नपां मित्रो विन्ध्यवीतिलपवङ्गम् कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते आतपी मण्डले मृत्यु पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वभवोद्भवः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते नक्षत्रग्रहताराण अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते नमः पूर्वाय गिरये लक्ष्मीमायाद्रये नमः ज्योतिर्गणानां पतये दिनादिपतये नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते जयाय जयभद्राय हर्यक्ष्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम् भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दगन्ध ईश्वरम्
भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे ॐ ह्रीं ह्रीं सः शिवसूर्याय नमः नित्यानन्दं नमो ॐ बां भानुनेत्राभ्यां नमः ॐ गं गशोल्काय सूर्यमूर्तये नमः नमोऽस्तुते ॐ मम्मर्गासनाय नमः यदि प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः कोटिसूर्यस्वरूपिणम् आनन्दकन्त ईश्वरं भक्तहृदय ॐ मम्मर्गासनाय नमः तबलाम्बोरुहारूढं दाडीमी कुसुमप्रभम् ईश्वरं स्फुरत्रक्तमहातेजो वृत्तमण्डलमध्यकम् अंसासक्तस्फुटस्वेत शनालाब्जकरद्वयम् एकास्यं चिन्तयेद्भानुं द्विनेत्रं रक्तवाससम् कोटिसूर्य ॐ गं कशोल्काय सूर्यमूर्तये नमः ॐ बां भानुनेत्राभ्यां नमः ॐ ह्रीं ह्रीं सः शिवसूर्याय नमः नित्यानन्दं नमोऽस्तुते वेदाक्ष्वकृतवश्चैव ऋतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः कोटिसूर्यस्वरूपिणम् आनन्दकन्त ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दकन्त ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेत्यम् अक्षयं ॐ ह्रीं ह्रीं सः शिवसूर्याय नमः ॐ ह्रीं ह्रीं सः सूर्याय नमः ॐ ह्रीं ह्रीं सः शिवसूर्याय नमः ईश्वरं भक्तहृदयनिवासिनं नित्यानन्दं नमोऽस्तुते कोटिसूर्यस्वरूपिणम् आनन्दकन्त ईश्वरम् ॐ ह्रीं ह्रीं सः शिवसूर्याय नमः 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 अगस्त्य ऋषिः अनुष्टुप् छन्दः आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ
शमन मायुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्महेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्राचिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः
चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जहेष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम स यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य च वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादा ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् My blessings to all of you. So, today we also have a beautiful release gift from Sri Kailasa Delhi. The Nityananda Hindu University offers this special course on plan and plant your future on the auspicious day of Pongal. So Pongal is Hindu harvest festival. This is celebrated to thank all the actors involved in creating bountiful harvest. This includes Surya, sun god, Varuna, rain god, Indra, and farm animals. The celebration is done with family, friends, and by sharing gifts with relatives. Today, this is the gift for all of you from Sri Kailasa. And Sri Kailasa is expanding in Caribbean with the inauguration of 3 new satsang centers in Trinidad and Tobago. My blessings to new centers coming up in Trinidad and Tobago, in Marabella, St. James and Barakpur in Trinidad. My blessings to all the center coordinators. I am with you guys. Be blissful, and I give you a few minutes. You can all register into the course nityanandahinduuniversity.org/daily satsang. My blessings to all of you. Tattvas, principles that are at the heart of the Pongal festival are gratitude, completion, creation, and physical well-being and strength. The special course on the occasion of Pongal, Plan and Plant Your Future, enables the learners to delve deep in these powerful cognitions and make them part of their inner software. Gratitude detoxes your being. Completion removes the dirt from your past.
Conscious planting creates your future, and practice of Pratama Vinyasa Krama detoxes your nadis and boosts your physical well-being. My blessings. Please register and complete the course on the site nityanandahinduuniversity.org/daily satsang. So with this, I bless you all. Let's all radiate with integrity, authenticity, responsibility, enriching, causing, living Shuddhatvaida Saivam. Paramashivoham. Om Nityananda Paramashivoham. The eternal bliss, Nityananda. Thank you. Be blissful.